ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरतिवन्तोऽष्टूयमानोऽप्यगुणो विवृर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य उणादिप्रकरणस्य तृतीयपादं पठन्तः स्मः। अस्य तृतीयस्य पादस्य अस्माकं क्रमे तत्र गतपाठः द्वितीयः पाठः प्रवृत्तः अभूत्। अस्मिन् द्वितीये पाठे तत्र सर्वादौ अस्माभिः सूत्रं पठितं। चमिमनिषुन्धिदसि जनिभ्यो युच्, चम्यादिभ्यः एभ्यः धातुभ्यः युच् इति प्रत्ययः भवति। यजिमनि शुन्धिदसि जनिभ्यो युच्। यजधातुः युजि यज्जुः मन्युः, ततः शुन्ध्युः दस्युः जन्युः, इमानि अत्र उदाहरणानि क्रमशः दृष्टानि। ततः भृजिमृङ्भ्यां युक्त्युकौ इति अग्रिमं सूत्रम् अस्माभिः पठितं। भृजिमृङ् आभ्यां धातुभ्यां युक् अपि च त्युक् इति एतौ प्रत्ययौ भवतः। तत्र भृत्युः मृत्युः इति उदाहरणद्वयं साधितं। ततः सर्ते रयुः इति अग्रिमं सूत्रम् अस्माभिः पठितं। सृधातोः अयुः इति प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। ततः तत्र पानी विषिभ्यः पः इति सूत्रं पठितं। पा इत्यादिभ्यः धातुभ्यः प इति प्रत्ययः भवति। तत्र पापं नेपः नीपः वेष्पः इत्यादीनि उदाहरणानि अस्माभिः साधितानि। तदनन्तरं च्युवः किच्चा इति अग्रिमं सूत्रं पठितं। च्यु धातोः पप्रत्ययः भवति, तस्य किद्वद्भावः भवति। च्युपः वक्त्रं च्युपः इति रूपमत्र साधितं। ततः स्तुवो दीर्घश्च इति अग्रिमं सूत्रं पठितं। स्तुधातोः पप्रत्ययः भवति, धातोः दीर्घश्च भवति। स्तूपः इति उदाहरणं साधितं। समुच्छ्रायः इति अर्थः च दृष्टः। ततः सुश्रुभ्यां निच्च इति अग्रिमं सूत्रं पठितम्। आभ्यां धातुभ्यां पप्रत्ययः भवति, सः नित् च भवति। नित्स्वरार्थं नित्करणं निददिदेशः नित्स्वरार्थः कृतः। तत्र सूपः शूर्पम् इति उदाहरणद्वयं साधितं। ततः कुयुभ्यां च इति अग्रिमं सूत्रं पठितं। कु अपि च यु आभ्यां तत्र पप्रत्ययः भवति, धातोः दीर्घः च भवति। कूपः यूपः इति उदाहरणद्वयं साधितं। ततः पुनः पठामि। खष्पशिल्प षष्प बाष्प रूप पर्पतल्पाः इति सूत्रं पठितं। खष्पादयः शब्दाः अत्र प्रत्ययान्ताः निपातिताः। कस्मिन् शब्दे किं किं निपातितम् इति अपि अस्माभिः मूले दृष्टं, व्याख्यायां च पठितं। तदनन्तरं स्तनि हृषि पुषि गदिमदिभ्यो णेरित्नुच् इति अग्रिमं सूत्रम् अस्माभिः पठितं। स्तन इत्यादिभ्यः धातुभ्यः ण्यन्तेभ्यः इत्नुच् इति प्रत्ययः भवति। स्तनयित्नुः हर्षयित्नुः पोषयित्नुः गदयित्नुः मदयित्नुः इत्यादीनि उदाहरणानि अत्र दृष्टानि। ततः गृहनिभ्यां क्त्नुः इति अग्रिमं
सूत्रं पठितं। कृ अपि च हन् आभ्यां धातुभ्यां क्तनुः इति प्रत्ययो भवति। तदनन्तरं गमेः सन्वच्चा इति अग्रिमं सूत्रं पठितं। गमधातोः तत्र इत्नुचिति प्रत्ययः भवति, सन्वद्भावः च तस्य भवति। जिगत्नुः इति रूपं साधितं। ततः दाभाभ्यां नुः इति अग्रिमं सूत्रं पठितं। दा अपि च भा आभ्यां धातुभ्यां नु इति प्रत्ययः भवति। दानुः दाता भानुः, भा धातुः भानुः इति च उदाहरणं साधितं सूर्यार्थे। ततः वचैर्गश्च इति अग्रिमं सूत्रं पठितं। वच धातोः नु प्रत्ययः, धातोः गकारान्तादेशश्च वग्नुः इति उदाहरणं साधितं। तदनन्तरं धेट् इच्च, धेट् इति धातुः अर्थात् धे इति तस्य अवशिष्यते। अस्मात् नु इति प्रत्ययः भवति। धातोः आकारस्य इकारादेशश्च भवति। गुणः भवति धेनुः इति रूपं साध्यते। धयति ताम् इति धेनुः। ततः सुवः किच् सुवः कित् इति अग्रिमं सूत्रं पठितं। सु धातोः नु प्रत्ययः भवति, किद्वद्भावश्च तस्य भवति। सूनुः इति उदाहरणं साधितं। ततः अग्रे जहातेर्द्वयन्तलोपश्च इति सूत्रं पठितं। हा धातोः नु इति प्रत्ययः भवति, धातोः द्वित्वं भवति, अन्त्यवर्णस्य च लोपः भवति। जह्नुः इति उदाहरणं साधितं। ततः स्थोणुः, स्था धातोः णु प्रत्ययः भवति इति अस्य अर्थः दृष्टः। स्थाणुः इति रूपं साधितं। ततः अजि वृरीभ्यो निच्च इति अग्रिमं सूत्रं पठितम्। अत्र अजि इत्यादि इति एतेभ्यः धातुभ्यः णु इति प्रत्ययः भवति, स च णित् भवति। अजैर्व्यघञपोः इत्यनेन अजस्थाने वि इति आदेशे कृते सति तस्य गुणञ्च विधाय वेणुः इति रूपं साधितं। ततः आम् अग्रे वेणुः इति पुनः रेणुः इत्यपि साधितं। वर्णुः इति वृधातुः वर्णुः, रीधातुः रेणुः इति च साधितं। क्रमशः रूपाणि साधितानि। ततः विषयः किच्च इति अग्रिमं सूत्रं पठितं। तत्र विष इति धातोः णु प्रत्ययः भवति, तस्य कित्वञ्च निपात्यते। विष्णुः इति रूपं साध्यते। ततः कृदाधारार्चिकलिभ्यः कः इति अग्रिमं सूत्रं पठितम्। अत्र कृदाधा रा अर्च कल एभ्यः धातुभ्यः कप् प्रत्ययः भवति इत्युक्तम्। बाहुलकात् क इत्यस्य इति संज्ञा न भवति। अतः कर्कः, दाकः, धाकः, राका, अर्कः, कल्कः इत्यादीनि उदाहरणानि अत्र साधितानि। ततः सृवृभूषुषिमुषिभ्यः कक् इति अग्रिमं सूत्रं पठितं। तत्र सृ इत्यादिभ्यः धातुभ्यः कक् इति प्रत्ययः भवति। सृकः, वृकः, भूकं, शुष्कः इत्यादीनि उदाहरणानि तत्र क्रमशः अस्माभिः दृष्टानि। तदनन्तरं शुकवल्कोल्काः इति नाम शुभे अन्त्यलोपः नाम तत्र उक्तं शुक अपि च वल्क्। वस्तुतः सूत्रार्थः कः? शुष्कवल्क उल्क् एते कप्रत्ययान्ताः प्रकृते निपात्यन्ते इति। अतः शुकः, उल्का एवम् इमानि उदाहरणानि अत्र दृष्टं। शुकः, वल्कम्, उल्का इति इमानि त्रीणि। तदनन्तरम् इण्भीकापाशल्यतिमर्चिभ्यः कन् इति सूत्रं पठितं। तत्र इण् इत्यादिभ्यः धातुभ्यः कन् इति प्रत्ययः भवति इति तत्र पठितं। ततः
उदाहरणानि एक इति शब्दः तत्र एके मुख्यान्य केवलाः इति एके इति उदाहरणं दत्तं। तत्र भेकः, काकः, पाकः, शल्कम् इति अत्तकः इत्यपि, एवं खलु। इमानि उदाहरणानि अत्र साधितानि। अत्त, ततः परन्तु इण भीकापाशल्यति अति, मर्चि, मर्कः इति च साधितं तत्र। इमानि उदाहरणानि साधितं। मर्कः शरीरवायुः इति तत्र दृष्टम्। एतावन्ति उदाहरणानि अस्माभिः गते पाठे पठितानि। एतावन्ति च सूत्राणि गते पाठे पठितानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। शुभेरत्यन्तलोप इति भलोप इत्यर्थः। कित्वान्न गुणः ग्रन्थिपर्णं शुकं बर्हपुष्पं स्थौणेयकुक्कुरे इत्यमरः। वल्कलमिति वल्कं वल्कलमस्त्रियामित्यमरः। उल्केति प्राचिकोल्का पिपीलिका इत्यमरः। इण्भीकापा इणगतौ ङिभि भये कै शब्दे पापाने शरगतौ अत। सातत्यगमने मर्चशब्दे चुरादिः एभ्यः कन्स् प्रत्ययः स्यात् नित्यं स्वरार्थम् इति। एतावत्पर्यन्तं वयं व्याख्याभागमपि अत्र पठितवन्तः। अयम् अस्माकं क्रमे उणादिप्रकरणस्य अस्य तृतीयस्य पादस्य द्वितीयः पाठः सम्पन्नताङ्गतः। अधुना तावत् अस्मत्क्रमे उणादिषु एवं वैयाकरणसिद्धान्तकौमुद्याः उणादिप्रकरणस्य तृतीयपादस्य तृतीयः पाठः आरब्धः भवति। अग्रिमं सूत्रम् अधुना वयं पठामः। नौ हः इति मूले व्याख्यायां च वर्तते। नौ इति सप्तम्यन्तं भवति, हः इति पञ्चम्यन्तं भवति। इणभीकापा इति सूत्रात् प्रकृते कन् इत्येतस्य अनुवर्तनं भवति। ततः सूत्रार्थः उच्यते व्याख्यात्र। ओहाक् त्यागे अस्मात् कन् स्यात् इत्यर्थः। उदाहरणं तु तत्र मूले च उक्तः सूत्रार्थः। जहातेः कन् स्यान्नौ, हा इति धातोः कन् इति प्रत्ययः भवेत् नौ उपपदे सति। निहाका गोधिका इति साध्यते उदाहरणम्। निहा ततः कन्, कनः क विशिष्यते। निहाक अदन्तलक्षणे टापि सति निहाका इति सिद्ध्यति। व्याख्याता कथयति निहाका गोधिका समे इत्यमरः इत्युक्तम्। ततः अग्रिमं सूत्रं पश्यामः। नौ सदेर्डिच्च इति। नौ इति सप्तम्यन्तं भवति, सदेः इति पञ्चम्यन्तं भवति, डित् इति प्रथमान्तं, च इति च अव्ययं भवति। सूत्रार्थः अत्रापि इण्भीकापा इति सूत्रात् कन् इति अनुवर्तते। सूत्रार्थो भवति नावुपपदे षड्ल धातोः कन् स्यात् सः च डित् भवति इत्यर्थः। डित्वाटिलोपः षत्वं सदिरप्रतेः इत्यनेन निष्कम् इति रूपम्। निष्कः मूले किमुच्यते? निष्कः अस्त्रीहेम्नि तत्फले इति। तर्हि नि सद् अपि च तत्र क एवं खलु। ततः तदेव अद् इत्येतस्य लोपः भवति खलु। नि ष क नि स क सदैरप्रतिस्थाने षत्वे निष्क इति सिद्ध्यति। एवं खलु।
हेम्नि सुवर्णार्थे भवति इति भावः। ततः प्रकृते नौ इति ग्रहणं द्रष्टव्यं, किमर्थं कृतम् इति बालमनोरमाकारः न कथयति। तत्त्वबोधिन्यामपि विचारः न दृश्यते। नौ हः इति पूर्वमासीत् खलु। नि उपपदे तत्र धातोः कन् प्रत्ययः विहितः, अत्रापि नि शब्दे उपपदे सन्धातोः कन् प्रत्ययः विहितः। अतः नौ इति अनुवृत्त्या एव सिद्धे पुनः नौ ग्रहणं स्पष्टतार्थं प्रपञ्चार्थं वा इत्येव दृश्यते। अस्तु, ततः स्यमेरीट् च इति अग्रिमं सूत्रं वर्तते। स्यमेः इति पञ्चम्यन्तं भवति, ईट् इति प्रथमान्तं भवति, च इति च अव्ययपदं भवति। इणभीकापा इत्यतः कन् इति अनुवर्तते। व्याख्याता सूत्रार्थं कथयति। स्यमुशब्दे अस्मात् कन् स्यात्, तस्य च इडागमः, कनः इडागमः भवति। स्यमीक इति रूपं, तर्हि स्यं का ईडागमः, स्यम् ईक स्यमीक इति रूपं सिद्धं भवति। मूले उक्तं स्यमीको वाल्मीकः वृक्षभेदश्च, एते अर्थाः भवन्ति। वल्मीकः, स्यमीको वल्मीकः वृक्षभेदश्च। ततः अग्रे कथयति, मूले इड् ह्रस्वः इति केचित्, तथा चेत् स्यमिकः इति उदाहरणं मूले प्रदत्तं वर्तते। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। अजियुधुनीभ्यः, मूले पश्यामश्चेत् अजियुधुनीभ्यो दीर्घश्च इति सूत्रं भवति। अजियुधुनीभ्यः इति पञ्चम्यन्तं भवति, दीर्घः इति प्रथमान्तं भवति, च इति च अव्ययं भवति। तत्र प्रकृते अपि इण्भीका इत्यादिसूत्रात् कन् इत्यनुवर्तते। व्याख्याता सूत्रार्थं कथयति। अजगतिक्षेपणयोः यु मिश्रणे अमिश्रणे च, अर्थात् यु मिश्रणामिश्रणयोः धूयकम्पने धीयप्रापणे एभ्यः कन् स्यादेषां दीर्घश्च इत्यर्थः। कन् भवति, येषां च दीर्घो भवति इति अर्थः अत्र सूत्रस्य भवति। तत्र क्रमशः उदाहरणम् उच्यते। वीक इति, तद् अजधातोः वी भवति, ततः कन् प्रत्ययः भवति। वीक इति अग्रे कथयति। अजधातोः कनि प्रकृतेर्वीभावे तस्य दीर्घत्वे दीर्घविधानसामर्थ्यात् गुणाभावः, नाम गुणः च अत्र न भवति इति भावः। सम्यक्, तर्हि वीका इति सिद्ध्यति। कः अर्थः? मूले उक्तं वीकः स्याद् वातपक्षिणोः, वातस्य पक्षिणश्च नाम इदम् अथवा संज्ञान्तरम् अथवा शब्दान्तरमिदं भवति इति भावः। ततः युधातोः कनि यूक, धातोः दीर्घः इत्यपि उक्तं खलु। यूका इति स्त्रियां साधितं वर्तते। व्याख्याता कथयति कनि धातोर्दीर्घः। यूका शिरसि स्वेदजजीवविशेषः भवति खलु, यूका इत्युच्यते। ततः धूको वायुः, एवं खलु। धूयकम्पने इत्येतस्मात् कनि अजियुधुनीभ्यः दीर्घश्च इत्यनेन कन् भवति। धूका वायोः नामान्तरं भवति, विभक्तिकार्यकृते धूकः इति सिद्ध्यति। नीधातोः कनि नीकः, वस्तुतः दीर्घस्य तु यु इत्यत्र एव अपेक्षा पतिता।
न नी इत्यत्रापि वर्तते, धू इत्यत्रापि वर्तते। कुतः? अन्यथा वि इत्यत्रापि अस्ति वस्तुतः, अन्यथा गुणः प्रवर्तेत, गुणः यथा न स्यात् तदर्थमयं दीर्घः, दीर्घविधानसामर्थ्यात् तु गुणः न भवति इति भावः। अग्रे सूत्रं भवति ह्रियोरश्चलो वा, मूले व्याख्यायाञ्च। ह्रियः इति तत्र पञ्चम्यन्तं भवति, रः इति षष्ठ्यन्तं, च इति अव्ययं भवति, लः इति प्रथमान्तं भवति, वा इत्यपि अव्ययं भवति। सम्यक्। इण्भीका इत्यादि सूत्रात् कन् इत्यनुवर्तते। व्याख्यातसूत्रार्थं कथयति ह्रीलज्जायाम् अस्मात् कन् धातोर्दीर्घत्वं रेफस्य लकारश्च वा इत्यर्थः। ह्रीकेति मूले उक्तं खलु, ह्रीका ह्लीका त्रपा मता इति। सम्यक्। त्रपा अर्थात् लज्जा इत्येतस्य नामान्तरद्वयमिदं भवति, एवं खलु। तर्हि ह्री कन्, ह्री का दीर्घ, ह्री का लत्वं विकल्पेन ह्रीक ह्लीक अदन्तलक्षणे टापि सति ह्रीका ह्लीका इति सिद्ध्यति विभक्तिकार्ये च कृते। तदेव व्याख्याता कथयति दीर्घविधानसामर्थ्यात् गुणाभावः ह्लीकेति रेफस्य लकारे रूपम् इति। अग्रिमं सूत्रं भवति शकेरुणोन्तोन्त्युनयः। पुनः पठामि, शकेरुणोन्तोन्त्युनयः इति भवति। तत्र शकेः इति पञ्चम्यन्तं पदं भवति। ततः उनों तों त्युनः इति प्रथमाविभक्ते बहुवचनान्तं भवति। उनश्च उन्तश्च उन्तिश्च उनिश्च उनों तों त्युनयः इति प्रथमा नाम इतरेतरयोगद्वन्द्वः भवति। कोऽर्थः कथयति व्याख्याता, शक्ल शक्तौ अस्मात् उन उन्त उन्ति उनि एते चत्वारः प्रत्ययाः स्युः। उनप्रत्ययः, उन्तप्रत्ययः, उन्तिप्रत्ययः, उनि अयञ्च प्रत्ययः। सम्यक्। मूले कथयति उन उन्त उन्ति उनि एते चत्वारः स्युः, नाम शकेः इति भावः। तर्हि शकधातोः उनि सति शकुनः इति उदाहृतम्। उन्ति प्रत्यये सति शकुन्तः, आं परन्तु नैव, द्वितीयः प्रत्ययः उन्त इति अस्ति। आं शकुन्तः। उन्ति प्रत्यये सति शकुन्तिः, उनि प्रत्यये सति शकुनिः। एते इमानि अत्र उदाहरणानि भवन्ति। तत्र व्याख्याता कथयति शकुन्तिपक्षी शकुनि शकुन्त शकुनद्विजाः इत्यमरः। एते अर्थाः अथवा पर्यायशब्दाः अस्य भवन्ति इति भावः। अग्रे सूत्रं भवति भुवो झिच् न भुवो झिच् इति। भुवः इति पञ्चम्यन्तं भवति, झिच् इति प्रथमान्तं भवति, एवं खलु। तत्र आम् प्रकृते झिच् झिच् इति प्रत्ययः एव अस्ति खलु। अतः सूत्रार्थः भूसत्तायाम् अस्मात् झिच् स्यात् झोन्तः इत्यन्तादेशः। सम्यक्। भवन्तिर्वर्तमानकालः, उदाहरणं किमस्ति? भवन्
भवन्तिः इत्यस्ति उदाहरणम्। तर्हि भूधातोः झिच् चकारः इति संज्ञकः झि इति अवशिष्यते। झकारस्य झोन्त इत्यनेन अन्तादेशः। भू अन्त इ धातोः गुणः अवादेशः। भवन्ति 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 व्याख्याता कथयति अन्तादेशे गुणोऽवादेशे च रूपं गुणे अवादेशे च रूपम् अस्तिर्भवन्ति परोऽपि अप्रयुज्यमानोऽस्ति इति भाष्यं न प्रयोगं दर्शयति व्याख्याता। अवन्तिरित्यादि सिद्ध्यर्थमाः बाहुलकादिति अस्तिर्भवन्ति परः भाष्ये प्रयोगः तत्र दृश्यते इति भावः। भवन्तिः अर्थात् वर्तमानकालः इत्युच्यते। पुल्लिङ्गे अयं रूपम् इदं रूपं तर्हि कथं रूपाणि स्युः? तद् भवन्तिः भवन्ती भवन्तयः भवन्तीं भवन्ती भवन्तीन् एवं रीत्या रूपाणि स्युः पुल्लिङ्गे यदि इदं रूपं स्यात्। अस्तु, ततः बाहुलकात् इति किं कथयति? मूले बाहुलकात् अवेश्च अवधातोः झि प्रत्यये अन्तादेशादिकं कृत्वा अवन्तिः वदेः वदन्ति वदधातोः वदन्तिः किं वदन्ति जनश्रुतिः इत्युच्यते। वदन्ती इति अस्ति चेत् तर्हि कृतिकारादत्तिनः इति ङीषि दीर्घान्तमपि श्रूयेत प्रयोगः स्यात् किं वदन्ति इति। सम्यक् इति विशिष्टाः प्रयोगाः अत्र पठिताः। ततः अग्रिमं सूत्रं कन्युचिक्षिपेश्च इत्यस्ति। कन्युच इति प्रथमान्तं भवति, क्षिपेः इति पञ्चम्यन्तं भवति, च इति अव्ययपदं भवति। तत्र सूत्रस्य अर्थः भवति अत्र चकारात् भूधातुः अपि स्वीक्रियते। व्याख्याता कथयति तद्मूलेपि उक्तं चाद्भुवः। व्याख्याता समग्रं सूत्रार्थं कथयति क्षिपप्रेरणे चकारात् भवतेः अपि कन्युच् प्रत्ययः स्यात्। नाम क्षिपप्रेरणे इत्यस्मात् अपि चकारात् भवतेः कन्युच् इति प्रत्ययः भवति इति सूत्रस्य अर्थः। सम्यक्। तत्र क्षिपण्युर्वसन्तः क्षिपधातोः कन्युचः अन्यु इति अवशिष्यते। क्षिप अन्यु क्षिपन्यु अणत्वं भवति क्षिपण्युः। वसन्तकालस्य नाम भवति क्षिपण्युः इति उज्ज्वलदत्तः। व्याख्याता कथयति अटकुवाङ्नो इति णत्वं भुवन्युः स्वामिसूर्ययोः। सम्यक् कथयति कन्युचः कित्वात् गुणाभावे उमङादेशे च रूपं किं भुवन्युः इति। सम्यक्। ततः भुवन्यः भुवन्युः स्वामी नाम स्वाम्यर्थे सूर्यार्थे च भवति तावदेव। अस्तु, अग्रे सूत्रमस्ति मूले व्याख्यायां च अनुनदेश्च इति। अनु इति प्रथमान्तं नदेः इति पञ्चम्यन्तं च इति अव्ययपदं भवति। चकारात् क्षिपपि अत्र स्वीक्रियते। तदेव कथयति चात् क्षिपेः। कोऽर्थः व्याख्यातः नद अव्यक्ते शब्दे इत्यस्मात् धातोः इत्यर्थः। चकारात् क्षिपेश्च नाम क्षिपधातोः अपि अनु स्यात्। अनु इति प्रत्ययः भवति। सम्यक्। तर्हि नद् अणुङः अनु इति अवशिष्यते। नद अनु नदनु नदनुर्मेघः। क्षिप अनु क्षिपणु विभक्तिकार्ये कृते क्षिपणुः वातः इत्युक्तम्। एवं खलु। अनुङित्वात् गुणाभावः
तदेव गुणः न भवति, अन्यथा क्षेपणुः इति भवति स्म इति भावः। सम्यक्। अग्रे सूत्रं वर्तते मूले व्याख्यायां च कृवृदारिभ्य उनन्, कृवृदारिभ्यः इति पञ्चम्यन्तं, पञ्चमी विभक्तेः बहुवचनान्तम्, उनन् इति प्रथमान्तम्। सम्यक्। कृवृदारि, दारि इति अण्यन्तः तत्र, तदेव व्याख्याता कथयति कृविक्षेपे वृवर्णे दृविदारणे अण्यन्तः एभ्यः उनन् इत्यर्थः। सम्यक् सम्यक्। तर्हि कृ उनन् धातोः गुणः तत्र कर उनन्, कर् उननः उन अवशिष्यते, कर उन करुण, णत्वे सति करुण इति सिद्ध्यति। करुणो वृक्षभेदः स्यात् करुणा च कृपामता इति मूले अस्ति। वृधातोः वरुणः, दृधातोः दारुणं, दारुणम् इत्यत्र धातुः दृविदारणे इति किल। तर्हि वृद्धिवर्णः कुतः आयातः? दारुण इत्यत्र उनन् इति अण्यन्तात् खलु। दारि, दारि अस्ति, न तु शुद्धः दृ इति, दारि। अणिरणिट् इत्यनेन लोपः भवति, दार उन दारुण, णत्वे सति दारुणः दारुणम् इति सिद्ध्यति। ततः अग्रे सूत्रं भवति मूले व्याख्यायां च त्रोरश्च लोभा, त्राः इति पञ्चम्यन्तं भवति, रः इति प्रथमान्तं भवति। ततः लः इति प्रथमान्तं भवति, वा इति अव्ययं भवति। सम्यक्। तत्र सूत्रार्थः द्रष्टव्यः। तृ इति धातोः उनन् इति प्रत्ययः भवति। धातोः च यः व्याख्याता कथयति खलु, तृपलवनसन्तरणयोः अस्मात् उनन् स्यात्, रेफस्य लकारः वा इत्यर्थः। सम्यक्। रेफस्य लत्वं विकल्पेन भवति इति भावः। तरुणस्तलुनो युवा, यूनः नामद्वयम् अथवा संज्ञाद्वयम् अथवा शब्दान्तरद्वयं, तरुणः तलुनः इति वा। तर्हि लत्वपक्षे तु तलुनः इति भवति, उननि गुणः भवति धातोः, तावदेव। रपरस्सं तदेव कथयति व्याख्याता, उननि धातोर्गुणः वयस्थस्तरुणो युवा इत्यमरः, अमरकोशे च इत्थम् उक्तं वर्तते इति भावः। समीचीनम्। ततः अग्रिमं सूत्रम् अधुना वयं पठामः। तत्र क्षुधिपीषिमिथिभ्यः कित् इति अस्ति मूले व्याख्यायां च सूत्रम्। क्षुधिपीषिमथिभ्यः इति पञ्चमी बहुवचनान्तं, कित् इति प्रथमान्तम्। तत्र व्याख्याता सूत्रार्थं कथयति। आम्, अत्र कृवृदारिभ्य उनन् इत्यतः उनन् इत्यनुवर्तते। व्याख्याता सूत्रार्थं कथयति, क्षुध बुभुक्षायां पिष अवयवे मिथः सौत्रः, मिथि, मिथि अर्थं मिथ धातु, सौत्रः एभ्यः कित् स्यात् इत्यर्थः। कः कित् स्यात्, परन्तु इति तु न लिखितवान् व्याख्याता। उनन् इति प्रत्ययः विधीयते, सः कित् भवति इति भावः। सम्यक्। क्षुधुनो म्लेच्छजातिः इति व्याख्यात्र क्षुधुन् इति लिखितमस्ति, वस्तुतः क्षुधुन्न इति लेखनीयं न वा।
कित्वान्न गुणः नाम लघुपदगुणः न भवति इति भावः। क्षुधुनः म्लेच्छजातिः। पिशधातोः पिश अवयव इति खलु उनन् पिशुनः कित्वात् गुणः न भवति, यतः कित्वारोपः कृतः अस्ति खलु। ततः मिथ् इति सौत्रधातोः उनि मिथुनम् इति च रूपं भवति। एवं किल। मिथुनं नाम युगलम् इति भावः। ततः अग्रिमं सूत्रमधुना पठामः। मूले व्याख्यायाञ्च दृश्यते फलेर्गुक् च। फलेः पञ्चम्यन्तं गुक् इति प्रथमान्तं च इति अव्ययम् कृदृदारिभ्य उनन् इत्यतः उनन् इत्यनुवर्तते। व्याख्यातः सूत्रार्थं कथयति फलनिष्पत्तौ अस्मात् उनन् स्यात् धातोर्गुगागमः च इत्यर्थः। फल उन गुगागमः फल्ग उन फल्गुन इति। फल्गुनः पार्थः अर्जुनस्य नाम विशेषः फल्गुन इति भवति। प्रज्ञाद्यण नाम स्वार्थे अणि फाल्गुनः अर्थः स एव, भिन्नोऽपि अर्थः भवितुम् अर्हति। तदेव कथयति व्याख्यातः ननु कथं फाल्गुन इत्यत आह प्रज्ञाद्यणिति इति अत्र विशेषः भवति। अग्रे सूत्रं वर्तते मूले व्याख्यायाञ्च अशेर्लशश्च इति। अशेः इति पञ्चम्यन्तं भवति। तत्र लशः इति प्रथमान्तं भवति, च इति अव्ययपदं भवति। सम्यक् कृवृदारिभ्यः इत्यतः उनन् इत्यनुवर्तते, इत्यादितः उनन् इत्यनुवर्तते। व्याख्यातः सूत्रार्थं कथयति अशभोजने अस्मात् उनन् धातोः लशादेशश्च इत्यर्थः। एवं खलु। अतः अश् उनन् अश उन धातोः लशादेशः लश उन शान्तः एव अयम् आदेशः ग्राह्यः। लशुन विभक्तिकार्ये कृते लशुनम् इति भवति। अग्रे कथयति मूले व्याख्यातः कथयति लशुनं गुञ्जनारिष्टमहाकन्दरसोनकाः इत्यमरः। नाम लशुनस्य इमानि नामानि तत्र भवन्ति। आयुर्वेदे प्रसिद्धम् औषधमिदं पाकपद्धतौ अपि प्रयुज्यते। अस्तु, ततः अग्रिमं सूत्रं भवति अर्जेर्णिलुक् च। सम्यक् अर्जेः इति तत्र पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनं। णिलुक् इति प्रथमान्तं भवति, च इति अव्ययम् अणेर्लुक् अणिलुक् षष्ठी समासः। ततः प्रकृते अपि कृ वृदारिभ्य इत्यादितः उनन् इति अनुवर्तते। व्याख्यातः सूत्रार्थं कथयति ऋज गतिस्थानार्जनोपार्जनेषु। सम्यक् नाम इति अर्थोपेतात् धातोः कथयति अस्मात् उनन् प्रत्ययः तत्सन्नियोगेन अणेर्लुक् च इत्यर्थः। तर्हि तत्र ऋज णिच् धातोः गुणः भवति। अर्जि उण णेः लुक् अर्ज उण एवं खलु। अनिडादिः आर्धधातुकत्वं परतः न लभ्यते, अतः अणेन णिटि इत्यस्य अप्राप्तौ लुग् विहितः। अर्ज उण अर्जुन विभक्तिकार्ये अर्जुन। तदेव व्याख्यातः जकारेण व्यवधानान् णत्वम्। अस्तु, तत्तु स्पष्टं। वलक्षोधवलोऽर्जुनः इत्यमरः एते
इमानि अर्थान्तराणि अपि तत्र भवन्ति। मूले तु अर्जुनः इति तावदेव उक्तम्। व्याख्याता कथयति अत्र णेरनिटीत्यनेनैव णेर्लोपे सिद्धे णेः अनिटि अनिडादौ एवं सत्यं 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 तेनैव सिद्धे णिलुक् चेति लुग्विधानं चिन्त्यप्रयोजनमेव, नाम तत्र प्रयोजनं चिन्तनीयमेव। हा सत्यं, णेरनिटि इत्यस्य प्राप्तिरस्ति एव खलु, मया नास्ति इत्युक्तं, तथा नास्ति। अनिडादि आर्धातुकत्वमेव अस्ति खलु ऊननः, तस्य इडागमः तु न सम्भवति एव खलु। चिन्त्यप्रयोजनमेव इति उक्तं। चिन्त्यं प्रयोजनं यस्य तद् चिन्त्यप्रयोजनम् इति भावः। अग्रे कथयति न च प्रत्ययलक्षणेन प्राप्तं लघुपदगुणं वारयितुं लघुविधानमावश्यकं। लुकि तु नलोताङ्गस्य इति निषेधान्न प्राप्तिरिति वाच्यं। लुग्विधानेऽपि उननमाश्रित्य लघूपदगुणस्य दुर्वारत्वात्। अथ यदि यथाकथञ्चित् एतद् ग्रन्थसमर्थने आग्रहः एवं वक्तव्यम्। अस्मिन् सूत्रे किदित्यनुवर्तेत, ततश्च उननः कित्वेन गुणो न भवति, लोपे तु स्यादेव गुणः इति वैपरीत्ये पर्यवस्यति इति। एवं सति अर्जुन इति रूपमेव न सिद्ध्येत्, तस्मात् किदिति नानुवर्तनीयमेव, लुग्विधानं च व्यर्थम् इति कथयति। अतः णेर्लुक् चिन्तनीयमित्येव ततः व्याख्यातुः अभिप्रायः। णेर्निटि इत्यनेनैव सिद्धौ जातायाम् इति भावः। सम्यक्। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। तृणाख्यायां मूले पश्यामश्चेत् तृणाख्यायां चित् इत्यस्ति। सम्यक्। तत्र तृणस्य आख्या तृणाख्या इति तत्र उच्यते। तृणाख्यायामिति सप्तम्यन्तं पदं भवति सूत्रे, चित् इति प्रथमान्तं भवति। तत्र तृणाख्या इत्येतस्य विग्रहं करोति। तृणस्य आख्या तृणाख्या, तस्यां सत्यां ऋजेर्जायमानः उनन् चित् स्यादित्यर्थः। चित्तभ्रमाः चित्वादन्तोदात्त इति। चित्वात् अन्तोदात्तः अर्जुनं तृणं, तदेव स्वरे एव विशेषः अत्र भवति इति भावः। अन्तोदात्तत्वं भवति तावदेव। सम्यक्। ततः अग्रे सूत्रं भवति अर्थेश्च। अर्थेः इति पञ्चम्यन्तं च इति अव्ययपदं भवति। सम्यक्। कृवृदादिभ्य उनन्नित्यतः उनन्नित्यनुवर्तते। सूत्रस्य अर्थः भवति, व्याख्याता कथयति ऋगतौ अस्माद् उनन् स्यात् सचिद् स्यादित्यर्थः। सम्यक्। तर्हि ऋ उन गुणः अर् उन रपरसन् भवति गुणः। अरुण णत्वं तदेव कथयति रसाभ्यामिति णत्वम् अर उन रसाभ्यामित्यनेन न वक्तव्यम्, अट्कुवाङ्गमित्यनेन वक्तव्यम्। अस्तु। अरुणो भास्करेऽपि स्याद् वर्णभेदेऽपि च त्रिषु इत्यमरः। सम्यक्। अग्रिमं सूत्रम् मूले व्याख्यायां च दृश्यते। अजियमिषीङ्भ्यश्च, एवं खलु अजियमिषीङ्भ्यः इति पञ्चमी बहुवचनान्तं च इति अव्ययपदं भवति। कृवृदादिभ्यः उनन्नित्यतः उनन्नित्यनुवर्तते। व्याख्याता सूत्रार्थं कथयति अजगतिक्षेपणयोः यम उपरमे शीं स्वप्ने एभ्यः उनन् स्यात् स च चिदित्यर्थः। सम्यक्। तस्य चित्वमपि क्रियते अत्र, तद् अन्तोदात्तस्वरार्थमेव तत्। तर्हि प्रथमः धातुः अज उनन्, अजैर्व्यघञपोः इत्यनेन वि इति आदेशः, वि उन धातोः गुणः अयादेशः, वे उन वय उन वयुन वयुनम् इति सिद्ध्यति। वयुनं देवमन्दिरं। सम्यक्। वयुनं देवमन्दिरम् एतदनन्तरं पूर्णविरामः स्थापनीयः मूले।
तदेव कथयति अजेर्विभावो गुणः अयादेशः। यमि अर्थात् यमधातोः यम उपरमे इत्यस्मात् धातोः उनन् यम उनन् यमुना यम उन यमुना अदन्तलक्षणेटापि यमुना कथयति यमुना शमनस्वसा इत्यमरः। सम्यक्। शीङ् इति धातुः अस्ति, तस्य उदाहरणमूले अस्ति शी उन धातोः उणः अयादेशः। शयुन विभक्तिकार्ये कृते शयुनः। अजगरः इति अजगरार्थे शयुनः इति सिद्ध्यति। सम्यक्। अग्रे सूत्रम् अग्रिमं सूत्रं प्रति व्याख्याता इङ्गितं करोति। वृतृवदि मूले सूत्रं पश्यामश्चेत् वृतृवदिहनिकमिकषिभ्यः सः इति तत्र सूत्रमिदं भवति। वृतृवदिहनिकमिकषिभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तं सः इति प्रथमान्तं भवति। व्याख्याता सूत्रार्थं कथयति वृवर्णे तृप्लवनतन्तरणयोः वदव्यक्तायां वाचि हनहिंसागत्योः कमुकान्तौ कषहिंसायाम् एभ्यः सप्रत्यय इत्यर्थः। स इति प्रत्ययः भवति। अत्र प्रत्ययस्य नाम एव स इति अस्ति। सम्यक्। उदाहरणानि द्रष्टव्यानि। प्रथमः धातुः वृ वर्णार्थकः वर्षम् इति दृश्यते, परन्तु सम् इति न स्यात्, षकारः एव स्यात्। यतः तत्र षत्वम् आदेशप्रत्ययोः इत्यनेन प्राप्तं भवति खलु। प्रत्ययावयवः सकारः अस्ति, अपि च व्याख्यायामपि वर्षम् इत्येव दृश्यते। तदेव कथयति प्रत्ययावयवत्वात् षत्वम्, अतः मूले परिष्कारः कर्तव्यः। स इति नास्ति, ष इति अस्ति। वर्षम्। तृप्लवनसन्तरणयोः तु तत्र तर्सम्, अत्रापि सत्वमेव दृश्यते। वस्तुतः षत्वं भवेत्, अत एव व्याख्याता कथयति तर्षमिति। तर्षो जग्धिरस्तु भोजनम् इत्यमरः। अतः तत्रापि मूले सकारः वारणीयः। पुनः लिखति तर्सः प्लवनसमुद्रयोः। अतः इदमपि न युज्यते, अत्रापि तर्षः प्लवनसमुद्रयोः इत्येव वक्तव्यं भवेत्। सम्यक्। अन्यथा षत्वं कथं वारणीयम्, अपि च व्याख्यायां षत्वं दृश्यते। परन्तु एकः विषयः, तत्त्वबोधिन्यां सकारयुक्तः पाठः दृश्यमानः अस्ति। पश्यन्तु तत्र वर्षं तर्समिति तितुतरत इति नेट्। षत्वं तु न भवति, बाहुलकेन षत्वे कर्तव्ये प्रत्ययसंज्ञायाः अप्रवृत्तेः। बाहुलकात् किमुक्तं षत्वे कर्तव्ये प्रत्ययसंज्ञायाः प्रवृत्तेः। एवमेव। तर्हि अत्र मतभेदः अस्ति। अतः एतादृशस्थितौ इदानीं कोशाः अपि द्रष्टव्याः। कोशेषु कथं पाठाः दृश्यन्ते, षत्वयुक्ताः वा सत्वयुक्ताः वा इति द्रष्टव्यम्। अस्तु। व्याख्याता अग्रे कथयति अत्रापि गुणे कृते षत्वम्। अग्रे सूत्रे धातुः दृश्यते वदि इति उक्तः खलु। तत्र कथयति मूले वत्सः वदधातोः सप्रत्ययः चर्त्वेन दकारस्य तकारः। एवं खलु। अत्र षत्वप्रसङ्गः नास्ति, निमित्ताभावात्। वत्सः वत्सं वक्षः। एवं वक्षसः अपि नामान्तरं भवति इति भावः। ततः अग्रे कथयति हंसः हनधातोः सप्रत्ययः नकारस्य नश्चावदान्तस्य झलित्यनेन अनुस्वारः। हंसः।
ततः अग्रे कथयति कंसोऽस्त्रीपानभाजनम् इति। नैव कक्षम् इत्यत्र व्याख्याता कक्षमग्रे आगमिष्यति। अस्तु, कंस इत्यत्रापि किमपि न कथयति। आम्, अग्रिमः धातुः कम् इति अस्ति खलु, ततः स प्रत्यये कंस अनुस्वारः कंस विभक्तिकार्ये कृते कंसः। ततः कषि कष इति अस्ति। कष स तत्र प्रक्रियां कथयन् अस्ति किम्? आम्, व्याख्याता कक्षमिति षड्होरिति कत्वं षड्होः कहसि कत्वं भवति। कक् यतः धातुः कः अस्ति कष् इति अस्ति खलु, कक् स तदनन्तरं षत्वं सकारस्य नाम प्रत्ययसकारस्य षत्वं कक्ष कक्ष कषयोः क्ष कक्षम् अरण्यम् इति कथयति। इमानि अत्र उदाहरणानि भवन्ति। अग्रे सूत्रं वर्तते, मूले व्याख्यायां च दृश्यते प्लुषेरच्चोपधायाः इति। सम्यक्। तत्र प्लुषेः इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। अत् इति प्रथमान्तम् उपधाय च इति अव्ययम् उपधायाः इति षष्ठ्यन्तं भवति। प्रकृते तृवृवति इति सूत्रात् सः इत्यनुवर्तते। व्याख्याता सूत्रार्थं कथयति प्लुषदाहे अस्मात् सः स्यात् उपधायाः अकारश्च इत्यर्थः। सम्यक्। तर्हि प्लुष स उपधायाः उकारस्य अकारः, प्लश् स षडोः कहसि, प्लक् स सस्य षत्वं प्लक् ष प्लक्ष विभक्तिकार्ये प्लक्षः इति सिद्ध्यति। कथयति प्लक्षश्च तिन्तिण्डी चिञ्चा इत्यमरः इति कश्चन वृक्षविशेषः भवति। अग्रिमं सूत्रं मनेर्दीर्घश्च इत्यस्ति। मनेः इति पञ्चम्यन्तं भवति, दीर्घः इति प्रथमान्तं, च इति अव्ययं भवति। वृतृवदि इत्यादिसूत्रात् साहित्यनुवर्तते। व्याख्याता सूत्रार्थं कथयति मनज्ञाने अस्मात् सप्रत्ययः धातोर्दीर्घश्च इत्यर्थः। सम्यक् इति सूत्रस्य अर्थः। तर्हि मन् स धातोः दीर्घः, मान स नश्चापदान्तस्य जरि मांस विभक्तिकार्ये कृते सति मांसम् इति सिद्ध्यति। तदेव कथयति नश्चापदान्तस्य इत्यनुस्वारः। अग्रिमं सूत्रम् अशेर्देवने इति। अशेः इति पञ्चम्यन्तं भवति, देवने इति सप्तम्यन्तं भवति। व्याख्याता कथयति अशुव्याप्तौ अस्मात् सप्रत्ययः देवने वाच्ये इत्यर्थः। एवं खलु, सप्रत्ययो भवति देवने वक्तव्ये। समीचीनं। ततः तदेव नाम सप्रत्ययः कुतः आयात इति चेत् तदेव ऋतृवदि इत्यादिसूत्रात्। ततः अश् स ततः तदेव कथयति अक्ष इति व्याख्याता कथयति वृश्चेति षत्वम् अश् स षडोः कहसि इति कत्वम् अक् स षत्वं नाम प्रत्ययसकारस्य षत्वम् अक्ष विभक्तिकार्ये कृते अक्षः इति सिद्ध्यति। द्यूतक्रीडायां येन क्रीड्यते अक्षः इति। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति स्नुवृश्चि। मूले सूत्रं पश्यामश्चेत् सूत्रं भवति स्नुवृश्चि कृत्यर्षिभ्यः कित् इति। तत्र स्नुवृश्चि कृत्यऋषिभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तं भवति। कित् इति प्रथमान्तं भवति।
ततः आम् तत्र सूत्रार्थः उच्यते व्याख्यात्र स्नुप्रस्रवणे ओवृश्चूच्छेदने कृतिच्छेदने ऋषिगतौ एभ्यः सप्रत्ययः स्यात् स च कित् स्यादित्यर्थः। तदेव वृतृवदि इत्यादि सूत्रात् स इति अनुवर्तते। अतः तर्हि स्नुप्रस्रवणे इति धातोः तत्र स प्रत्ययः स्नु स षत्वं भवति स्नुष अदन्तलक्षणेटापि स्नुषा इति भवति। कित्वान् गुणः एवं खलु तत्र पुत्रस्य पत्नी स्नुषा इति भवति। सम्यक् पुत्रवधूः इति भावः। ततः अग्रे धातुः उक्तः व्रश्च इति, तस्य रूपं दृश्यते वृक्ष इति कथयति। वृक्ष इति व्याख्याता कथयति। व्रश्च धातोः सन्निधस्य कित्वात् ग्रहिज्येति सम्प्रसारणं स्कोः इति लोपः, नाम स्कोः संयोगाद्योरन्ते इति सलोपः। चोः कुरितु कुत्वं सस्य षत्वे च रूपम् एवं खलु, नाम प्रत्ययसकारस्य षत्वे च रूपं भवति। अतः वृक्ष वृक्ष विभक्तिकार्ये कृते वृक्षः इति सिद्ध्यति। सम्यक्। ततः कृतिच्छेदने इत्युक्तं खलु, तस्य उदाहरणं दीयते कृत्सम् उदकं। तर्हि कृतधातोः सप्रत्ययः कृत्स विभक्तिकार्ये कृते कृत्सम्। कः अर्थः? उदकम् इत्यर्थः। सम्यक्। अग्रिमः धातुः ऋषिगतौ, ऋष इति अवशिष्यते। ऋष स षडः कहसि ऋक् स आदेशप्रत्यययोः ऋक् ष कषयोः क्ष ऋक्ष विभक्तिकार्ये कृते ऋक्षम् इति सिद्धम्। सम्यक्। ऋक्षं नक्षत्रम् इत्युक्तम्। अग्रिमं सूत्रं भवति ऋषेर्जातौ इति। ऋषेः इति पञ्चम्यन्तं, जातौ इति सप्तम्यन्तं भवति। वृद्रुवदि इत्यादि सूत्रात् सः इत्यनुवर्तते। कोऽर्थः कथयति व्याख्याता। ऋषिगतौ इत्यस्मात् जातौ सप्रत्ययः स्यात् स च किदित्यर्थः। पूर्वसूत्रेण एव सिद्धे इदं सूत्रं नियमार्थं ऋषेर्जातावेव सप्रत्ययः इत्यर्थः। तेन यौगिकेन भवति, अन्येभ्यस्तु उभयत्रापि भवति इति। सम्यक्। अतः तत्र मूले उक्तं ऋक्षः अद्रिभेदे भल्लूके शोणके कृतवेधने ऋक्षम् उक्तं च नक्षत्रे इति विश्वः इति अन्ये अर्थाः भवन्ति। नाम जातौ इदं भवति इति भावः। नियमार्थं भवति इति तत्र नियमः व्याख्यात्रा सूक्त एव, नाम सम्यक्तया उक्तः एव। अग्रे सूत्रं भवति उन्दिगुधिकुषिभ्यश्च। उन्दिगुधिकुषिभ्यः इति पञ्चम्यन्तं भवति, च इति अव्ययपदं भवति। प्रकृतेपि वृद्रुवदि इत्यादि सूत्रात् स इति अनुवर्तते। व्याख्याता सूत्रार्थं कथयति उन्दीक्लेदने गुधरोषे कुशनिष्कर्षे एभ्यः सह स्यादित्यर्थः। तर्हि उन्द् स अनिदिताम् इति न लोपः। उद् स खरिच इति चर्तुम् उत्स उत्सः प्रस्रवणं, नाम प्रपातविशेषः इति भावः। गुधधातोः तदेव कथयति उत्सः प्रस्रवणं वारि इत्यमरः। गुत्स गुधधातोः स इति प्रत्ययः भवति। चर्त्वेन धकारस्य तकारः भवति गुत्स स्तबकः इति उच्यते। पुष्पाणां स्तबकविशेषः, समूहविशेषः। ततः खरिचति चर्तुम् इत्युक्तमेव। अस्तु। ततः अग्रे धातुः भवति कुश, कुशिभ्यः अन्तिमः कुश स षडः इति कः कुक् स आदेशप्रत्ययः कुक् ष कुक्ष विभक्तिकार्ये कृते कुक्षः। जठरम् अर्थात्
उदरम् इति भावः सम्यक् इति अयं विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। रौद्रार्हन्ति च नैर्महर्षिभिरार्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च उणादिप्रकरणस्यास्य तृतीयस्य पादस्य तृतीयः एष पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।